तस्य क्रोधाभिभूतेन मया मूलक्षयः कृतः विनष्टा जानकी नूनं न हि दत्तप्रदृश्यते लङ्कायां कश्चिदुत्तेश सर्वापस्मीकृता पुरी यदि तद्विह तं कार्यं मम प्रज्ञा विपर्ययात् इहैव प्राणसंन्यासो ममाभि हयद्य रोचते किमग्नौ निबदां यद्य आहोस्वित् वडवामुखे शरीरमाहो सत्त्वानां दत्मि सागरवासिनां गतं हि जीवता शक्यो मया द्रष्टुं हरीश्वरः दौवा पुरुषशार्दूलौ कार्यसर्वस्वकादिना मया खलु दते वेदं रोषदोषात् प्रदर्शितम् प्रदितं त्रिषु लोकेषु कवित्वमनवस्थितं तिगस्तु राजसं भावम् अनीसमनवस्थितम् ईश्वरेणाभियद्रकान्मया सीता न रक्षिता विनष्टायां तु सीतायां दावुभौ विनिश्यस्यत दयोर्विनाशो सुग्रीव सबन्धुर्विनश्यति एतदेव वचः श्रुत्वा भरतो भ्रातृवत्सल धर्मात्मा सह शत्रुघ्न कथं शक्ष्यति जीवितुम् इक्ष्वाकुवंशे धर्मिष्ठ गतेनासंशयम् भविष्यन्ति प्रजा सर्वा शोकसन्तापपीडिता तदहं भाग्यरहितो लुप्तधर्मार्थशङ्करः।